Namaste devotees. This mantra is considered to be the king of all mantras of Lord Narasimha, and this mantra is named as Mantra Raja. By listening to this powerful mantra with devotion for 108 times, sins of all previous births will be destroyed. Shaya Apasmaradi Rogas, that is, diseases, will be destroyed, and fears will be destroyed. Before listening to the mantra, if you are new to the channel, subscribe the channel, press the nearby bell icon and select all options. Also comment as Om Shri Narasimhaya Namaha. मंत्रराज इति प्रोक्तं सर्वपापविनाशनं क्षयापस्मारकुष्ठादि तापज्वरनिवारणम् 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 मंत्रराज इति प्रोक्तं सर्वपापविनाशनं क्षयापस्मारकुष्ठादि
शयापस्मारकुष्ठादितापज्वरनिवारणम् मन्त्रराज इति प्रोक्तं सर्वपापविनाशनम् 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 शयापस्मारकुष्ठादितापज्वरनिवारणम्
मन्त्रराज इति प्रोक्तं सर्वपापविनाशनं क्षयापस्मारकुष्ठादितापज्वरनिवारणम् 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 मन्त्रराज इति प्रोक्तं सर्वपापविनाशनं
क्षयापस्मारकुष्ठादितापज्वरनिवारणम् मन्त्रराज इति प्रोक्तं सर्वपापविनाशनम् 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 क्षयापस्मारकुष्ठादितापज्वरनिवारणम्
मन्त्रराज इति प्रोक्तं सर्वपापविनाशनं क्षयापस्मारकुष्ठादितापज्वरनिवारणम् मन्त्रराज इति प्रोक्तं सर्वपापविनाशनं क्षयापस्मारकुष्ठादितापज्वरनिवारणम् मन्त्रराज इति प्रोक्तं सर्वपापविनाशनं क्षयापस्मारकुष्ठादितापज्वरनिवारणम् मन्त्रराज इति प्रोक्तं सर्वपापविनाशनं क्षयापस्मारकुष्ठादितापज्वरनिवारणम् मन्त्रराज इति प्रोक्तं सर्वपापविनाशनं क्षयापस्मारकुष्ठादितापज्वरनिवारणम् मन्त्रराज इति प्रोक्तं सर्वपापविनाशनं क्षयापस्मारकुष्ठादितापज्वरनिवारणम् मन्त्रराज इति प्रोक्तं सर्वपापविनाशनं क्षयापस्मारकुष्ठादितापज्वरनिवारणम् मन्त्रराज इति प्रोक्तं सर्वपापविनाशनं क्षयापस्मारकुष्ठादितापज्वरनिवारणम् मन्त्रराज इति प्रोक्तं सर्वपापविनाशनं क्षयापस्मारकुष्ठादितापज्वरनिवारणम् मन्त्रराज इति प्रोक्तं सर्वपापविनाशनं क्षयापस्मारकुष्ठादितापज्वरनिवारणम् मन्त्रराज इति प्रोक्तं सर्वपापविनाशनं क्षयापस्मारकुष्ठादितापज्वरनिवारणम् मन्त्रराज इति प्रोक्तं सर्वपापविनाशनं क्षयापस्मारकुष्ठादितापज्वरनिवारणम् मन्त्रराज इति प्रोक्तं सर्वपापविनाशनं क्षयापस्मारकुष्ठादितापज्वरनिवारणम् मन्त्रराज इति प्रोक्तं सर्वपापविनाशनं क्षयापस्मारकुष्ठादितापज्वरनिवारणम् मन्त्रराज इति प्रोक्तं सर्वपापविनाशनं क्षयापस्मारकुष्ठादितापज्वरनिवारणम् मन्त्रराज इति प्रोक्तं सर्वपापविनाशनं क्षयापस्मारकुष्ठादितापज्वरनिवारणम् मन्त्रराज इति प्रोक्तं सर्वपापविनाशनं क्षयापस्मारकुष्ठादितापज्वरनिवारणम् मन्त्रराज इति प्रोक्तं सर्वपापविनाशनं क्षयापस्मारकुष्ठादितापज्वरनिवारणम् मन्त्रराज इति प्रोक्तं सर्वपापविनाशनं क्षयापस्मारकुष्ठादितापज्वरनिवारणम् मन्त्रराज इति प्रोक्तं सर्वपापविनाशनं क्षयापस्मारकुष्ठादितापज्वरनिवारणम्
मन्त्रराज इति प्रोक्तं सर्वपापविनाशनं क्षयापस्मारकुष्ठादितापज्वरनिवारणम् मन्त्रराज इति प्रोक्तं सर्वपापविनाशनं क्षयापस्मारकुष्ठादितापज्वरनिवारणम् मन्त्रराज इति प्रोक्तं सर्वपापविनाशनं क्षयापस्मारकुष्ठादितापज्वरनिवारणम् मन्त्रराज इति प्रोक्तं सर्वपापविनाशनं क्षयापस्मारकुष्ठादितापज्वरनिवारणम् मन्त्रराज इति प्रोक्तं सर्वपापविनाशनं क्षयापस्मारकुष्ठादितापज्वरनिवारणम् मन्त्रराज इति प्रोक्तं सर्वपापविनाशनं क्षयापस्मारकुष्ठादितापज्वरनिवारणम् मन्त्रराज इति प्रोक्तं सर्वपापविनाशनं क्षयापस्मारकुष्ठादितापज्वरनिवारणम् मन्त्रराज इति प्रोक्तं सर्वपापविनाशनं क्षयापस्मारकुष्ठादितापज्वरनिवारणम् मन्त्रराज इति प्रोक्तं सर्वपापविनाशनं क्षयापस्मारकुष्ठादितापज्वरनिवारणम्